Good afternoon, my dear friends. Today, let us discuss snow words with some examples. Write answers by selecting one suitable word out of the two, that is am or na means yes or no. Kim eshah vrukshah am. Kim eshah manushyah na. Kim एषः गजः न. किम् एषः गुल्मः न. किम् एषा बालिका न. किम् एतत् पुष्पं न. किम् एषः भल्लुकः न. किम् एषा अजा आम. किम् एतत् विमानम् आम. किम् एषः रथः आम. अभ्यास एकत्रिंशत् मीन्स् 31. एक्सर्सैज् नम्बर् 31. एस् नो वर्ड्स्. चित्रं दृष्ट्वा आम् अथवा न इति अनयोः उचितपदं योजयित्वा रिक्तस्थानानि पूरयन्तु. आन्सर् द फालोयिङ्ग् क्वेश्चन्स् बै सिलेक्टिङ्ग् वन् सुटेबल् वर्ड् औट् आफ् द टु, आम् और् न. नम्बर् वन् पिचर्, किम् एतौ गजौ? न. नम्बर् टु पिचर्, किं ते पेटिके? आम्. नम्बर् त्री पिक्चर्, किम् एते फले? न. नम्बर् फोर् पिक्चर्, किम् एते पुस्तके? न. नम्बर् फैव्, किम् एते छात्रे? आम्. किं तानि पर्णानि? आम्. किम् एतौ वृद्धौ? न. किं तौ तरुणौ? न. किम् एते अजे? आम्. किं तौ वैद्यौ? देर् आर् टीचर्स् इन् द पिक्चर् एण्ड् दे हेव् आस्क्ड् वेदर् दे आर् डाक्टर्स्, सो आन्सर् इस् नो. किं तौ वैद्यौ? न. नौ लेट् अस् सी द नेक्स्ट् एक्ससैज़्. एक्ससैज़् नम्बर् 32. अभ्यासः द्वात्रिंशत्. उत्तराणि लिखन्तु. रैट् आन्सर्स् आम् अथवा न. चित्रक्रमाङ्क एक, किम् एते वानराः? आम्. किं ते मयूराः? न. किम् एतानि वस्त्राणि? आम्. किं ताः कर्तयः? आम्. किम् एताः नर्तक्यः? आम्. किं ताः वृद्धाः? न. किम् एताः चटकाः? न. किं तानि आम्राणि? न. किम् एते वृक्षाः? न. किं ते सर्पाः? न. नौ लेट् अस् सी द नेक्स्ट् एक्ससैज़्. एक्ससैज़् नम्बर् 33. अथ अभ्यास त्रयत्रिंश. हेल्प् कालम्स् आम् एषः न एषः. उदाहरणानुसारम् उत्तराणि लिखन्तु. आन्सर् द क्वश्चन्स् अकार्डिङ्ग् टु द एक्साम्पल्स्. नम्बर् वन् एक्साम्पल्, किम् एषः गुल्मः? न. एषः वृक्षः. नम्बर् टु,
किम एषः सिंहः आम एषः सिंहः किम एतौ कपोतौ किम एतौ कपोतौ न एतौ मयूरौ किम एतानि विमानानि न एतानि लोकयानानि नंबर 5 किम एते द्विचक्रिके आम एते द्विचक्रिके नंबर 6 किम एषा सम्मार्जनी आम एषा सम्मार्जनी नंबर 7 किम एते शुकाः न एते बकाः किम एते पुस्तके आम एते पुस्तके किम एतौ हस्तौ न एतौ पादौ किम एतानि फलानि न एतानि पर्णानि ध्यानेन पठन्तु अस्ति तथा नास्ति किम एषः वृक्षः अस्ति आम एषः वृक्षः अस्ति किम सः मयूरः अस्ति न सः मयूरः नास्ति सः शुकः अस्ति किम एषः कपोतः अस्ति आम एषः कपोतः अस्ति किम सः सौचिकः अस्ति आम सः सौचिकः अस्ति किम एषः वैद्यः अस्ति न एषः वैद्यः नास्ति एषः अध्यापकः अस्ति किम सः सैनिकः अस्ति आम सः सैनिकः अस्ति किम एषः रुग्णः अस्ति न एषः रुग्णः नास्ति एषः स्वस्थः अस्ति किम सः रजकः अस्ति न सः रजकः नास्ति रजकः मीन्स वॉशरमैन सः नापितः अस्ति नापितः अर्थ बार्बर अभ्यासः चतुर्त्रिंशत् एक्सरसाइज नंबर 34 उदाहरणानुसारं प्रश्नानां उत्तराणि लिखन्तु आंसर द क्वेश्चन एज शोन इन द एग्जांपल्स एग्जांपल नंबर 1 किम एषा कलिका अस्ति न एषा कलिका नास्ति एषा लता अस्ति लता मीन्स क्लाइंबर किम सा दर्वी अस्ति न सा दर्वी नास्ति सा चालनी अस्ति एग्जांपल नंबर 3 किम एषा लेखनी अस्ति न एषा लेखनी नास्ति एषा अंकनी अस्ति एग्जांपल नंबर 4 किम सा गृहरोधिका अस्ति मीन्स लिजार्ड आम सा गृहरोधिका अस्ति किम एषा मयूरी अस्ति आम एषा मयूरी अस्ति एग्जांपल नंबर 6 किम सा स्थालिका अस्ति न सा था स्थालिका ना अस्ति सा वेल्लनी अस्ति किम एषा गोशाला अस्ति न एषा गोशाला नास्ति एषा अश्वशाला अस्ति किम सा पेटिका अस्ति आम सा पेटिका अस्ति एक्सरसाइज नंबर 35 अभ्यासः पञ्चत्रिंशत् उदाहरणानुसारं प्रश्नान् उत्तरन्तु
answer the question as shown in the example. Example number 1. Kim etat phalam asti? Na etat phalam na asti. Etat pushpam asti. Example number 2. Kim tat vatayanam asti? Vatayanam means window. Na tat vatayanam na asti, tat dwaram asti. Question number 3. Kim etat mandiram asti? Aam. Kim etat mandiram asti? Na etat mandiram na asti, etat griham asti. Kim tat udyanam asti? Aam. Tat udyanam asti. Question number 5. Kim etat amram asti? Aam etat amram asti. Question number 6. Kim tat kadali phalam asti? Aam tat kadali phalam asti. Kim etat upanetram asti? Aam etat upanetram asti. Kim tat mukham asti? Na tat mukham na asti, tat netram asti.